अत्युत्पादभयक्षोभक्षुद्रशान्तिदकारणम् कूष्माण्डरुद्रवेतालशाकिन्यादिभयापहम् स्मरणादेव जन्तूनाम् ब्रह्महत्यादिनाशनम् अस्मात्परतरम् स्तोत्रम् नास्ति लोकत्रयेऽम्बिके एतन्नाम सहस्रस्य पठनात् सकृदेव हि महापातकयुक्तोऽपि शिवसायुज्यमाप्नुयात् प्रयोगलक्षणम् वक्ष्ये शृणु शैलसुतेऽधुना पञ्चम्यामथवाष्टम्याम् दशम्याम् वा विशेषतः स्नात्वा शुभासने स्थित्वा ध्यायम् श्रीनटनायकम् प्रजपेद्वादशावृत्त्या सर्वान् कामान् लभेन्नरः आर्द्रायाम् प्रातरारभ्य नटराजस्य सन्निधौ आसायम् प्रजपेदेतद्येवम् संवत्सरत्रयम् तस्य भक्तस्य देवेशो नटनम् दर्शयेत् प्रभुः बिल्ववृक्षस्य निकटे त्रिवारम् प्रजपेदितम् षड्भिर्मासैर्महैश्वर्यम् लभते न चिरान्नरः अनेन स्तोत्रराजेन मन्त्रितम् भस्म धारयेत् भस्मावलोकनान् मृत्युर्वश्यो भवति तत्क्षणात् सलिलम् प्राशयेत् धीमान् मन्त्रेणानेन मन्त्रितम् सर्वविद्यामयो भूत्वा व्याकरोत्यश्रुतादिकम् नाटकादिमहाग्रन्थम् कुरुते नात्र संशयः चतुर्थ्यन्तम् समुच्चार्य नामैकैकम् ततो जपेत् पञ्चाक्षरम् तथा नाम्नाम् सहस्रम् प्रजपेत् क्रमात् एवम् त्रिवारम् मासानामष्टाविंशतिके गते निग्रहानुग्रहौ कर्तुम् शक्तिरस्योपजायते नाम्नामादौ तथान्ते च पञ्चाक्षरमहामनुम् जप्त्वा मध्यस्थितम् नाम निर्नमोऽन्तम् सदा सकृत् चतुर्थ्यन्तम् जपेद्विद्वान् त्रिवर्षम् च त्रिमासकैः अणिमादिमहासिद्धिरचिरात् प्राप्नुयात् ध्रुवम् सर्वेष्वपि च लोकेषु सिद्धः सन् विचरेन्नरः लक्ष्मीबीजद्वयक्षिप्तम् आद्यम् तन्नामयः शिवे वाञ्छिताम् श्रियमाप्नोति सत्यमुक्तम् वरानने हृल्लेखामन्त्रसंयुक्तम् पूर्ववत्संयुतम् जपेत् योगसिद्धिर्भवेत् तस्य त्रिचतुः पञ्चवत्सरैः किमत्र बहुनोक्तेन या सिद्धिरभीप्सिता ताम् सिद्धिम् लभेन्मर्त्यः सत्यमेव मयोदितम् कण्ठदघ्नजले स्थित्वा त्रिवारम् प्रजपेदितम् रिपूनुच्चाटयेत् शीघ्रम् एकेनैव दिनेन सह दक्षिणाभिमुखो भूत्वा धृत्वा आर्द्रवसनम् शुचिः शत्रुनाम समुच्चार्य मारयेति पदाङ्कितम् पठेदिदम् स्तवम् क्रोधात् सप्तकृत्वस्त्रिभिर्दिनैः सरिपुर्मृत्युगेहस्य ध्रुवमातिथ्यभाग् भवेत् हरिद्रया नटाधीशम् कृत्वा प्राणान् प्रतिष्ठिपेत् पीतपुष्पैः समभ्यर्च्य स्तोत्रमेतज्जपेन्नरः स्तम्भयेत् सकलान् लोकान् किमिह क्षुद्रमानुषान् आकर्षणाय सर्वेषाम् उत्तराभिमुखो जपेत् वाञ्छितायोषितः सर्वास्तथा लोकान्तरस्थिताः यक्षाश्च किन्नराश्चापि राजानो वशमाप्नुयुः कुम्भस्थितम् जलम् स्पृष्ट्वा त्रिवारम् प्रजपेदिदम् महाग्रहगणग्रस्तानभिषेकम् च कारयेत् जलस्पर्शनमात्रेण मुच्यते च ग्रहादिभिः किमत्र बहुनोक्तेन सिद्ध्यन्त्यखिलसिद्धयः साक्षान्नटेश्वरो देवो वश्यो भवति तत्क्षणात् अस्मात्परतरा सिद्धिः का वास्ति कथय प्रिये निष्कामस्याचिरादेव ब्रह्मज्ञानमवाप्यते तस्मात् सर्वप्रयत्नेन यतिभिर्ब्रह्मचारिभिः वनस्थैश्च गृहस्थैश्च सर्वैर्जप्यम् प्रयत्नतः नित्यकर्मवदेवेदम् स्तोत्रम् जप्यम् सदादरात् ब्रह्मादयोऽपि यन्नाम पाठस्यैव प्रसादतः सृष्टिस्थित्यन्तकर्तारो जगताम् चिरजीविनः यदिदम् मुनयः सर्वे हयग्रीवादयः पुरा
पठित्वा परमाम् सिद्धिम् पुनरावृत्तिवर्जिताम् प्रापिरेतदिदम् स्तोत्रम् पठत्वमपि शैलजे अस्मात्परतरम् वेद्यम् नास्ति सत्यम् मयोदितम्।